मिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। तावत् आदौ प्रमुखाः वार्ताः। बलात् धनग्रहण प्रकरणे आपदलस्य विधायकः नरेश बाल्यानः निगडितः। आततायिना सह श्रव्याङ्कनाधारेण अभवत् तस्य निगडनम्। राजस्थाने अवैध धर्मान्तरणं निरस्तुं राज्यप्रशासनं प्रस्तुष्यति विधेयकं। लव जिहाद इत्येतस्य धर्मान्तरणस्य च विरुद्धं कठोरदण्डस्य भवेत् विधानम्। कोलकातानगरे इस्कॉन संस्था अद्य बांग्लादेशस्य अल्पसंख्याकानां सुरक्षायै प्रार्थनासभायाः कुर्यात् आयोजनम्। बांग्लादेशे एकः हिन्द्वर्चकः पुनरपि निगडितः जातः। सीरिया देशस्य अलेप्पो क्षेत्रे विद्रोहिणाम् आधिपत्यं। राष्ट्रपतेः बशर अल असद इत्येतस्य वर्धिताः समस्याः। रशिया देशेन विद्रोहिषु कृतं वायवीयम् आक्रमणम्। विश्वशत्रुञ्जय प्रतियोगितायां डी गुकेकस्य चीनदेशस्य जिंग लिरेन इत्येतस्य च मध्ये षष्ठचरणपरा स्पर्धा अद्य। पञ्चस्पर्धासु उभौ अपि समत्वे स्थितौ। साम्प्रतं वार्ताः विस्तृतीकृताः। दिल्ल्यारक्षिबलेन ह्यः आम आदमी पार्टी इत्येतस्य दलस्य विधायकः नरेश बाल्यानः बलात् धनग्रहणप्रकरणे निगडितः। दिल्ल्यारक्षिबलदलेन एतत् कार्याचरणम् एकस्य ध्वन्यङ्कनस्य आधारेण कृतम्। भाजपादलेन आम आदमी पार्टी इत्येतं दलम् आततायिनां बलात् धनग्रहणकर्तॄणां दलम् इति उक्तम्। आपदलेन ध्वन्यङ्कनं निराधारं मिथ्यापूर्णम् इति तावत् घोषितमस्ति। महाराष्ट्रे महायुति प्रशासनस्य शपथग्रहण समारोह सम्बद्धं समाकलनं साम्प्रतं स्पष्टीभूतम्। ऐषमः डिसेम्बर मासस्य 5मे दिनाङ्के सायं 5 वादने मुम्बईनगरस्य आजाद मैदान इत्यत्र महायुति प्रशासनस्य शपथग्रहण कार्यक्रमस्य आयोजनं जायेत। प्रधानमन्त्री नरेन्द्र मोदी अपि एतस्मिन् शपथग्रहण समारोहे भागं गृह्णीयात्। महाराष्ट्रे भाजपादलस्य प्रदेशाध्यक्षः चन्द्रशेखर बावनकुलेः सामाजिकान्तर्जालपटले एक्स इत्यत्र सन्देशमाध्यमेन एतत् सम्बद्धां घोषणां कृतवान्। इतः पूर्वं नवम्बर मासस्य 23 दिनाङ्के महाराष्ट्र विधानसभा निर्वाचनपरिणामे महायुत्या प्रकृष्टविजयः अधिगतः आसीत्। महाराष्ट्र निर्वाचने महायुत्या 35,200 आसनेषु विजयः अवाप्तः आसीत् इति तावत् अवधातव्यम्। राजस्थानस्य मुख्यमन्त्रिणः भजनलाल शर्मणः अध्यक्षतायाम् आयोजिते मन्त्रिमण्डलीयोपवेशने अनेके निर्णयाः महत्त्वपूर्णाः जाताः। भजनलाल प्रशासनेन धर्मान्तरणं निरस्तुं विधानसभायाम् ऐषमः राजस्थान विधिविरुद्ध धर्मान्तरण प्रतिषेध विधेयकं विधानसभायाम् आनेतुं निर्णीतम्। राज्यस्य विधिकार्यमन्त्री जोगराम पटेलः उक्तवान् यत् सम्प्रति राज्ये अवैधरूपेण धर्मान्तरण निरसन विषये कश्चन अपि विशिष्टः विधिः नास्ति। अतः एषः प्रस्तावः विचाराय मन्त्रिमण्डलीयोपवेशने अनुमोदितः। हिंदुस्तान प्रदेश में और हिंदुस्तान में संवैधानिक अधिकार है कि वो अपनी मर्जी से अपने धर्म को माने, धर्म की पालना करे, पूजा पद्धति अपनावे। प्रदेश में अगर कोई व्यक्ति किसी दूसरे धर्म के व्यक्ति को प्रलोभन देता है। भारते इटली देशस्य राजदूतः एंटोनियो बार्टोली इत्यसौ बांग्लादेशे हिन्दुसमाजम् उद्दिश्य हिंसा प्रकरणाद्यनुगुणं प्रतिक्रियापरं वक्तव्यं प्रकाशितवान्। तत्पक्षतः उक्तं गतं यत् इटली देशः सर्वदैव धर्मान् विशेषतः अल्पसंख्याकान् प्रति पूर्णसम्मानप्रदर्शनपरः भवति। अस्माभिः एतदर्थं सर्वतः पदक्षेपादिकं विधीयते अपि। अतः एतदेव सुनिश्चेतुम् अस्माकं विश्वासः यत् समस्यायाः एतस्याः अचिरात् समाधानं जायेत इति। Italy has always been for the full respect of all the confessions, all the religions, and all, especially the minorities, on one side. And the second is that we have always been working for the stability of this region. So, of course, we hope this can be settled.
संयुक्त राष्ट्र शांति स्थापना योगे अग्रिमसत्रार्थं भारतस्य पुनरपि चयनं जातम्। संयुक्त राष्ट्रे शांति स्थापना योगद्वारा भारतं प्रभावितराष्ट्रेषु शान्तिप्रयासानां समर्थनं करोति एव। भारतं संयुक्तराष्ट्रशान्तिसेनायां योगदानकर्तृषु राष्ट्रेषु अन्यतमम् अस्ति। एतस्मिन् आयोगे आहत्य 31 सदस्यदेशाः सम्मिलिताः सन्ति। एतेषां देशानां संयुक्तराष्ट्रमहासभया, सुरक्षापरिषदा, आर्थिकसामाजिकपरिषदा च चयनं जायते। प्रसारभारत्याः अध्यक्षः नवनीत सहगलः दिवसेषु एतेषु दूरदर्शनाकाशवाण्योः विविधकेन्द्राणि गत्वा तत्तत् केन्द्रस्थितिं तत्रत्य कार्यनीतिं समीक्षमाणः समालक्ष्यते। एतस्मिन्नेव क्रमे असौ दूरदर्शनाकाशवाण्योः चण्डीगढकेन्द्रस्य अपि यात्रापुरस्सरं निरीक्षणं विहितवान्। तेन तत्र उक्तं यत् देशस्य दूरदर्शनाकाशवाण्योः एतादृशेषु केन्द्रेषु सम्प्राप्य कर्मरतान् जनान् सर्वान् स्वस्वकेन्द्रगतानां कार्यक्रमाणां समुत्कृष्टनिर्माणार्थं ततः तदीय समुचितप्रसारणार्थमसौ प्रेरयति इति। एतस्मिन्नेव क्रमे प्रसारभारत्यां कार्यरताः जनाः परामर्शप्रदानाय अपि निर्दिष्टाः। यतः प्रसारभारती गता निखिला अपि प्रसारणसेवा इतोपि यथायुगं ज्ञानदायिनी मनोहारिणी च सिद्धा स्यादिति। एतत् प्रतिपादनक्रमे एव तेन निरूपितं यत् प्रसारभारत्याः स्वकीयः ओवर् द टॉप किं वा OTT इत्याख्यः मञ्चः वेब्स् नाम्ना उपलब्धः, यदि प्रयोगे जनाः अवश्यं भवेयुः रुचिमन्तः इति। हमारा जो नया OTT प्लेटफॉर्म वेव्स है, ये एक पूरा एक तरह से वन स्टॉप शॉप की तरह से इसको हम लोगों ने लॉन्च किया है। आप अपने अगर बचपन की यादें ताज़ा करना चाहते हैं, साफ सुथरा परिवार के लिए मनोरंजन चाहते हैं और साथ साथ देश दुनिया की खबरें चाहते हैं, बच्चों के लिए गेम्स चाहते हैं और अगर आप शॉपिंग का भी सुविधा लेना चाहते हैं और स्पोर्ट्स लाइव देखना चाहते हैं, तो हमारा जो वेव्स नेटवर्क है, वेव्स प्लेटफॉर्म है, जो कि फ्री में है। तावत् प्रसारभारत्याः अध्यक्षः नवनीत सहगलः संसूचितवान् यत् OTT इत्याख्ये मञ्चविशेषे वेब्स् इत्यस्य उपलब्धिः 13 भाषासु इदानीम् इति। 13 लैंग्वेजेस को हमने इंजेस्ट किया है, 13 लैंग्वेजेस ऑन बोर्ड है, लेकिन हम सभी रीजनल लैंग्वेजेस को इसमें डालेंगे। हमारे देश की सभी जो क्षेत्रीय भाषाएं हैं, उनसे संबंधित जो भी कंटेंट है, फिल्में हैं, उनके सीरियल्स हैं, वो सब हम इस पे डालेंगे। और अभी हमने नेशनल न्यूज़ चैनल्स इसमें डाले हैं। हम आगे जाकर इसको क्षेत्रीय जो न्यूज़ चैनल हैं, धीरे धीरे उनको भी इस पे डालेंगे। कुरुक्षेत्रे अन्ताराष्ट्रीय गीता महोत्सवम् उपलक्ष्य ब्रह्मसरोवरतटे शिल्पमेलकस्य आयोजनं जायमानमस्ति। ध्यातव्यमस्ति यत् गीता महोत्सवः एतस्मिन् क्रमे डिसेम्बर् मासस्य 15 दिनाङ्कं यावत् समायोजितः स्यात् इति। अवधेयास्पदम् एतदपि यत् नवम्बर् मासस्य 5 दिनाङ्कतः ब्रह्मसरोवरे गीता महोत्सवस्य मुख्यकार्यक्रमाः समारब्धाः भवेयुः। यूक्रेन देशस्य राष्ट्रपतिः वोलोडिमिर् ज़ेलेन्स्की इत्यसौ रशियादेशविरुद्धं संघर्षं समापयितुं सङ्केतितवान्। परं तेन एतदर्थं नेटो इत्येतेन समूहेन सुरक्षायाः आश्वासनं काङ्क्षितमस्ति। वोलोडिमिर् ज़ेलेन्स्की इत्येतेन तावत् उक्तं यत् रशियादेशविरुद्धं जायमाने आक्रमण-प्रत्याक्रमणक्रमे स्वदेशस्य नाम यूक्रेन देशस्य क्षेत्राणि सम्प्रभुतासम्पन्नानि सर्वतः रक्षितानि च स्युः। तदर्थं यदि नेटो इत्येषः समूहविशेषः समुचितम् आश्वासनं प्रयच्छति तदैव यूक्रेनदेशपक्षतः अपि युद्धस्य एतस्य समापनं क्रियेत इति। वस्तुतः अनतिचिरमेव संयुक्तराज्यामेरिकादेशे ख्यापितात् राष्ट्रपतिनिर्वाचनपरिणामात् परं डोनाल्ड् ट्रम्प् इत्येतस्य नाम्नः विनिर्धारणे सति एव रशिया यूक्रेनदेशयोः मध्ये युद्धविरामः सम्भाव्यमानः अस्ति इति वैश्विके पटले विशेषतः अवधातव्यतथ्यम्। सिंगापुरदेशे आयोज्यमानायाः विश्वशत्रुञ्जयप्रतियोगितायाः 5मे क्रमे ह्यः भारतस्य डी गुकेशः अथ चीनदेशस्य जिङ्ग् लिरेन् इत्यसौ च सम्मुखौ जातौ, यत्र पुनरपि स्पर्धा समत्वे समाप्तिं गता। इतः प्राक् क्रीडितेषु 4 क्रमेषु क्रीडकद्वयमध्ये रोचकस्पर्धाः सर्वैः दृष्टिं गताः। शुक्रवासरे अपि तावत् क्रीडिते 4थे क्रमे द्वयोः मध्यगता स्पर्धा समत्वे आसीत् समाप्ता।
ध्यातव्यमस्ति यत् एतस्याः विश्वशत्रुञ्जयप्रतियोगितायाः प्रथमे क्रमे चीनदेशस्य जिङ्ग् लिरेन् इत्यसौ जयं लब्धवान्। ततः द्वितीयः क्रमः प्रतियोगितायाः एतस्याः समत्वे समाप्तः। पुनः तृतीये क्रमे भारतस्य डी गुकेशः लिरेन् इत्येतं विरुध्य जयं लब्धवान्। एवं 14 क्रमसमन्वितायां विश्वशत्रुञ्जयप्रतियोगितायाम् एतस्यां साम्प्रतम् एकं क्रमं विजित्य भारतस्य डी गुकेशः चीनदेशस्य डिङ्ग् लिरेन् इत्येषः च समत्वं भजतः। अद्य तावत् षष्ठक्रमस्य स्पर्धा जायेत। सीरियादेशस्य अलेप्पो क्षेत्रे विद्रोहिभिः आधिपत्यं विहितमस्ति। विद्रोहिणः सैनिकेषु अपि आक्रमणं कृतवन्तः। राष्ट्रपतेः बशर् अल् असद् इत्येतस्य समस्याः तावत् वर्धिताः सन्ति। एतस्मिन् क्रमे रशियादेशेन विद्रोहिषु तावत् वायव्यमपि आक्रमणं विहितमस्ति। प्रियदर्शकाः, अत्र भवतः सर्वान् वयं स्मारयामः यत् संविधानगतसंस्कृतसंस्करणम् आश्रित्य अद्य प्रातः 7:30 वार्तावल्याः अभिनवाङ्कस्य पुनः प्रसारणं द्रष्टुं शक्यते इति। सद्य एव लोकार्पितं भारतीय संविधानस्य अभिनवं संस्कृतसंस्करणम्। अस्मिन् अवसरे संस्कृते संविधानस्य लोकार्पणं महत्वपूर्णम् उपलब्धिः अस्ति। एतेन सहैव वार्ता संस्करणम् एतदधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।